ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तः कौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तद्धितेषु चातुरर्थिकप्रकरणे भवामः। अस्मिन् चातुरर्थिकप्रकरणे अस्माभिः अस्य चातुरर्थिकप्रकरणस्य अस्माकं क्रमे द्वितीयः पाठः गतपाठः सम्पन्नः। तस्मिन् पाठे सर्वादौ तावत् मतोश्च बह्वजङ्गात् इति तत्र सूत्रस्थम् अवशिष्टं विचारमादाय अस्माभिः प्रवृत्तं। तत्र सूत्रार्थः तु कृत एव आसीत्। सैद्रकावतम् इति उदाहरणमपि तत्र साधितं। नाम तादृशात् शब्दात् यदि मतुप्रत्ययः कृतः भवति, यः शब्दः बहुवच भवति अथवा यत् प्रातिपदिकं बहुवच भवति, तस्मात् तत्र ऐ इति प्रत्ययः भवति तादृशात् मतुबन्तात्। अतः सैद्रकावतम् इत्यादीनि रूपाणि सिद्ध्यन्ति। तत्र आहिमतम् इति द्व्यचकात् विहितस्य मतुबन्तस्य तु द्व्यचकात् विहितात् मतुबन्तात् तु तत्र नाम अच् प्रत्ययः न स्यात्, तत्र अणैव स्यात् इति एतदर्थं मतोश्च बह्वजङ्गात् इत्यस्मिन् सूत्रे बह्वच् ग्रहणं कृतम्। अपि च अङ्गग्रहणं तत्र बह्वच् इति तद्विशेषणं, नाम बह्वच् इत्यस्य तद्विशेषणं भवति किम् अङ्गग्रहणं। मत्वन्तस्य विशेषणं तु न भवति। नाम तत्र बह्वच यद् वर्तते तत् तद् अङ्गमपेक्षितं यस्मात् मतुप् विहितः भवति, न तु मतुबन्तम् अङ्गम् अत्र अपेक्षितं बहुवच् इति एतदर्थं तत्र अङ्गग्रहणं कृतम् इत्यपि विषयः अस्माभिः पठितः। तदनन्तरं सूत्रं पठितम् अस्माभिः बह्वचः कूपेषु इति। नाम बह्वच्कः यः शब्दः अथवा यत् प्रातिपदिकं यत् सुबन्तं वा, तस्मात् कूपानाम् अर्थे गम्यमाने अथवा कूपार्थे गम्यमाने तत्र ऐ प्रत्ययः भवति, अणं प्रबाध्य च भवति। तत्र दीर्घवरत्रेण निर्वृत्तः दैर्घवरत्रः कूपः इति रूपं सिद्धं भवति। ततः परं तत्र सूत्रं पठितमस्माभिः उदक्चपिपाशः इति। तस्य सूत्रार्थः दृष्टः। विपाशः उत्तरे कूले, कूले नाम तटे, ये कूपाः तेषु वक्तव्येषु ऐ प्रत्ययः भवति इत्यर्थः। तत्र चोक्तम् अबह्वत्यर्थः आरम्भः, नाम द्व्यचकादपि स्यात् इति ऐ प्रत्ययः। अतः तत्र उक्तम् उदाहृतं दन्तेन निर्वृत्तः दान्तः कूपः इति। एवं किल। तर्हि प्रकृते ऐ इति स्वरे विशेषः भवति। यत् स्वरश्रवणेन एव तत्र अयं कूपः नाम तत्र उत्तरकूले विद्यमानः वर्तते, नाम विपाशनद्याः उत्तरकूले विद्यमानः भवति इति स्पष्टता जायते। तत्र प्रत्युदाहरणमपि दृष्टम्। उदक्किं दक्षिणतः कूपैषु दक्षिणतः कूपेषु अणेव, नाम दक्षिणतः कूपः यदि विवक्षणीयः तर्हि तत्र तु नाम विपाशनद्याः दक्षिणदिशि यदि कूपः तर्हि तत्र तु अण एव भवति इति। अतः तत्रापि यद्यपि रूपं तु इदमेव सिद्ध्यति, किम् दान्तः, परन्तु स्वरभेदकारणात् स्पष्टं भवति अस्याः उत्तरे कूले ये निवसन्ति ते ञित्स्वरमुच्चारयन्ति, अस्याः तत्र दक्षिणे कूले ये निवसन्ति ते ञित्स्वरं नोच्चारयन्ति इति तत्र सूत्रकारस्य महती काचित् सूक्ष्मेक्षिका।
ततः परं सूत्रं पठितम् अस्माभिः सङ्कलादिभ्यश्च इति। सङ्कलादिगणे पठितेभ्यः शब्देभ्यः अपि तत्र ऐ इति प्रत्ययः भवति। तत्र कूपेषु इति नानुवर्तते व्याख्यानात्, तस्य कृते उक्तं कूपेषु इति निवृत्तं। सङ्कलेन निर्वृत्तं साङ्कलं पौष्कलम् इति उदाहरणद्वयं तत्र दृष्टं। सङ्कलादिगणस्य सङ्कलादिगणपठिताः शब्दाः च दृष्टाः। ततः परं स्त्रीषु सौवीरसाल्वप्राक्षु इति सूत्रं पठितं। तस्य तत्र स्त्रीलिङ्गेषु तत्र देशेषु तत्रापि ते के देशाः सौवीरदेशाः विवक्षिताः भवन्ति वा, साल्वदेशाः अथवा प्राग्देशाः विवक्षिताः भवन्ति वा, तर्हि तद्देशेषु वाच्येषु ऐ प्रत्ययः भवति। तर्हि तत्र सौवीरे अस्माभिः उदाहृतं दत्तामित्रेण निर्वृत्ता दात्तामित्री नगरी, साल्वे उदाहृतं वैदुहूमाग्नि, प्राची उदाहृतं माकन्दी इति। तदनन्तरम् अस्माभिः सूत्रं पठितं सुवास्त्वादिभ्योऽण् इति। सुवास्त्वादिगणपठिताः शब्दाः अपि दृष्टाः। तत्र ऐ न भवेत्, अयः अपवादः अणेव भवेत्, एतदर्थं विशेषेण अयम् आरम्भः कृतः। तत्र सुवास्तोः अदूर्भवं नगरं वा अथवा यत्किमपि वा तत् सौवास्तवं भवति इति उदाहरणमपि दृष्टं। सुवास्तुः इति नद्याः नामविशेषः। ततश्च वर्णोः अदूरभवं वारणवम् इति, तत्र वर्णुः काचित् नदी तस्याः नाम वर्णुः इति, अतः तस्याः दूरभवं वारणवम् इति भवति इत्यपि अस्माभिः तत्र पठितम्। एवञ्च तत्र उक्तं मूले अपि अणग्रहणं नद्यां मतुपः बाधनार्थं, नाम नदीवाचकात् अस्मात् शब्दात् सुवास्तु अपि च वर्णु इति उकारान्तात् नद्यां मतुप इत्यनेन मतुप्रत्ययः यथा न स्यात्, परन्तु अणेव स्यात्, एतदर्थं प्रकृते अणग्रहणं कृतम् इत्युच्यते। नाम मतुपः अपि अत्र पठितेभ्यः शब्देभ्यः बाधः भवतु, मतुप् न भवतु, अणेव भवतु, तदर्थं विशेषेण अणग्रहणं कृतम्। अन्यथा सूत्रारम्भसामर्थ्यादपि अयो बाधः भवति स्म इति। एवं खलु? अतः तत्र प्रयोगः साधितः। तत्र सौवास्तवी नाम स्त्रीलिङ्गे यदि सुवास्तवोः अदूरभवा काचिन्नगरी यदि अस्ति, तर्हि तत्र स्त्रीलिङ्गे अण्णन्तत्वात् टिड्ढाण इत्यनेन ङीपि सति सौवास्तवी इति रूपमपि साधयितुं शक्यते इति तत्र स्त्रियामपि एकम् उदाहरणं प्रदत्तम् इति। अयम् एतावान् विषयः अस्माभिः गते पाठे पठितः। ततश्च तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः इत्थम् आसीत्। ननु ओरञ् इत्येव सिद्धे पुनर्विधिसामर्थ्यादेव तदनुवृत्तौ अणि सिद्धे पुनरनुग्रहणं व्यर्थम् इत्यतः आह अणुग्रहणम् इति। तत्पूर्वं व्याख्यातमेव, अतः अस्माभिः इदानीं रोणि इति सूत्रमेव आरम्भात् पठनीयं वर्तते। समीचीनं भवतु। तर्हि एतत् सूत्रं पठामः। सूत्रं भवति रोणि इति। कथं सूत्रस्य विग्रहः इति चेत्, अत्र विग्रहः इत्यादिकं किमपि नास्ति, अत्र एकमेव पदं वर्तते रोणि। प्रथमविभक्तेः एकवचनान्तम् इदं पदं भवति रोणि इति। ततः तत्र तदेव सुवास्त्वादिभ्योऽण् इत्यस्मात् अण् इति अनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययाः परश्च अपि च अस्मात् रोणि इति सूत्रादारभ्य अस्माकं
चातुरर्थिकप्रकरणस्य अस्य तृतीयः पाठः अपि आरब्धः भवति, तदपि स्मर्तव्यम्। अस्माकं क्रमे तृतीयः पाठः। अस्तु, तर्हि अणः अण तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति एतत् सर्वमपि अत्र अनुवृत्त्या लभ्यते इति अस्माभिः विचारितम्। इदानीम् अर्थः द्रष्टव्यः। आदौ व्याख्यातारं पश्यामः किं कथयति। रोणि इति प्रथमान्तं नास्ति, परन्तु तत्र उच्यते व्याख्यात्र लुप्तपञ्चमीकम् इदम् इति। नाम लुप्तपञ्चमीकम् इदं वर्तते। नाम प्रकृते वस्तुतः पञ्चमी विभक्तिः वर्तते, रोण्याः इति वा किमपि अत्र अस्ति, परन्तु सा पञ्चमी न श्रूयते, तस्याः लुक् अत्र आश्रितः वर्तते सूत्रकारेण इत्युच्यते। एवं किल। तदन्तादिति नाम सूत्रार्थः क्रियते, तत् पश्यन्तु किमुक्तं। रोणीशब्दात् तदन्तात् अण्, नाम रोणीशब्दात् तदन्ताच्च अण् इति। नाम रोणि इत्यस्मात् शब्दादपि अण् भवति। रोणि इति शब्दः यस्य अन्ते वर्तते तस्मादपि अण् भवति इति उच्यते। एवं किल। तर्हि मूले किं कथयति तत् पश्यन्तु। कूपायोपवा कूपायोपवा क्षन्तव्यः कूपायोपवादः इति। नाम तत्र बहवचः कूपेषु इत्यनेन यः ऐं विधीयते तस्य अयः अयम् अपवादः वर्तते। कः? रोणि इति। अतः रोणिशब्दात् तदन्ताच्च अण् भवति। तदेव गतसूत्रात् स्वास्त्वादिभ्योऽण् अस्मात् सूत्रात् अस्माभिः तत्र अण् इत्यस्य अनुवर्तनं स्वीकृतम्। अतः रोणि, अतः प्रकृते अस्माभिः रौणः आजकरौणः इति रूपद्वयं साधयिष्यते। अपि च उक्तं कूपाय यः वर्तते, अर्थात् कूपार्थेषु यः कूपेषु वाच्येषु यः तत्र अय् प्रत्ययः क्रियते तस्य अयः अयम् अपवादो भवति इत्युक्तम्। अतः तत्र रूपं साधनीयं वर्तते रौणः इति। ततः पूर्वं किं कथयति तत्र व्याख्याता तदन्तादिति। मूले उक्तं खलु रोणिशब्दात् तदन्ताच्च इत्युक्तं। तत्र उक्तं तत्र उच्यते येन विधिः इति सूत्रस्थभाष्यात् इति। येन विधिस्तदन्तस्य इति सूत्रभाष्यात् इह प्रत्ययविधावपि तदन्तविधिरिति भावः। येन विधिस्तदन्तस्य इति सूत्रभाष्ये उक्तं वर्तते। तत्र उक्तं यत् प्रत्ययविधावपि तदन्तविधिरिति भावः। नाम प्रत्ययविधौ सत्यपि प्रकृते तदन्तविधिः भवति इति। सम्यक्। यतः तत्र पूर्वं पठितं खलु अस्माभिः समासप्रत्ययविधौ प्रतिषेधः, समासविधौ प्रत्ययविधौ च प्रतिषेधो वक्तव्यः इति खलु पठितं। तर्हि प्रतिषेधः वक्तव्यश्चेत् कथं वा अत्र कस्य प्रतिषेधः? तदन्तविधेः प्रतिषेधः वक्तव्यः। तर्हि कथं वा आजकरौणः इत्यादीनि रूपाणि साध्यन्ते? एवं खलु। अतः प्रकृते नाम तत्र तदन्तादपि इति भवति। नाम रोणिशब्दात् तु भविष्यति एव, तदन्तादपि भवति इति भाष्यप्रामाण्यमादाय तदन्तादपि अत्र वयम् अणप्रत्ययं कुर्मः। सम्यक्। इदानीम् अग्रे उच्यते रौण इति। रोण्या निवृत्तः कूपः इत्यर्थः। नाम रौणः कः भवति? रोण्या निवृत्तः कूपः। नाम काचित् रोणी वर्तते, तया यः कूपः निर्मीयते सः कूपः तत्र रौणः कूपः भवति इत्यर्थः इति विग्रहः तत्र प्रदर्श्यते व्याख्यात्रा।
रौण इति अग्रे कथयति। मया सम्यगेव पठितं खलु। रौण्यानिवृत्तः कूपः रौणः कूपः इति भवति। अस्तु अग्रे पश्यन्तु। आजकरौण इति अजकरोण्या निवृत्तः इत्यर्थः। अणिमस्य अणि यस्य इति ईकारलोपः इति। अतः प्रकृते अजकरोणशब्दात् अण इति प्रत्ययः ज्ञातव्यः। तेन आदिवृद्धिः भवति। आजकरोणि अलोपः आजकरोण सु अम् आजकरोणः इति रूपं सिद्धं तत्र भवति। इति उदाहरणं तत्र सिद्धं भवति। अत एव मूले पश्यन्तु तत्र रोणिशब्दान्ताच्च अण कूपोऽयपवादः नाम कूपार्थे यः अयि प्राप्तः भवति तस्य अयम् अपवादः भवति। अतः रौणः आजकरौणः इति रूपद्वयम् अस्माभिः साधितमेव इति एतावानेव विशेषः च अस्मिन् सूत्रे भवति। सम्यक्। एवञ्च प्रकृते एतत् सूत्रगतः विचारः अपि समाप्तः। इदानीम् अग्रिमं सूत्रं पश्यामः। कोपधाच्च इति अग्रिमं सूत्रम्। तत्र सूत्रस्य पदच्छेदः द्रष्टव्यः। कोपधात् इति पञ्चमी विभक्तेः एकवचनं भवति। च इति अव्ययपदं भवति। तत्र ककारः उपधा यस्य सः कोपधः एवं रीत्या विग्रहः क्रियते कोपधात् इत्यस्य। एवं खलु। ततश्च प्रकृते तदेव सुवास्त्वादिभ्योऽण् इत्यस्मात् अण् तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति एतेषाम् अनुवर्तनं भवति। सम्यक्। तत्र उदाह्रियते। मूले तु तावत् कथयति अण् अयोपवादः नाम एतेन अण् भवति। नाम कोपधात् शब्दात् चातुरर्थिके अर्थे चातुरर्थिके गम्यमाने तत्र अण् इति प्रत्ययः भवति अयं प्रबाध्य इति अर्थः। समीचीनं। तर्हि तदेव उदाह्रियते किं कारणच्छिद्रकः कूपः इति। तर्हि कथम् अत्र विग्रहः कर्तव्यः इति चेत् व्याख्याता कथयति कर्णच्छिद्रकेण निवृत्तः कूपः इति। नाम कश्चन वर्तते तस्य नाम वर्तते कर्णच्छिद्रकः। तेन कर्णच्छिद्रकेण यः कूपः निर्वृत्तः निवृत्तो नाम निर्मितः सः अयं कूपः कारणच्छिद्रकः कूपः भवति। एवं खलु। तर्हि कर्णच्छिद्रक इत्यस्मात् शब्दात् अणप्रत्ययः भवति आदिवृद्धिः तद्धितेषु चामादेः इत्यनेन। अतः कारणच्छिद्रक अण। कारणच्छिद्रक इत्यत्र ककारोत्तरवर्ती यः अकारः तस्य लोपः क्रियते। कारणच्छिद्रक इति सिद्ध्यति। ततः सुप्रत्ययः सस्य ऋत्वे विसर्गे सति कारणच्छिद्रकः इति रूपं सिद्धं भवति। तदनन्तरं तत्र उदाह्रियते कार्कवाकम् इति। कथं विग्रहः कृकवाकुना निर्वृत्तः कूपः इति। कश्चन वर्तते तस्य नाम वर्तते कृकवाकु। तेन निर्वृत्तः अर्थात् तेन निर्मितः कूपः कः भवति कार्कवाकः इति वक्तव्यं। यद्यपि मूले किमस्ति कार्कवाकं परन्तु कदाचित् तस्य नाम नपुंसकलिङ्गे अपि भवितुमर्हति। तत्र क्लेशो नास्ति।
अतः कृकवाकु इत्यस्मात् शब्दात् अणप्रत्ययः आदिवृद्धिः, ऋस्थाने आर् इति वृद्धिः। अतः कार्कवाकु तस्य उकारस्य स्थाने, नाम कार्कवाकु इत्यत्र अन्ते यः उकारः तस्य ओर् गुणः इत्यनेन गुणः कार्कवाको पुनः अस्य ओ इत्यस्य स्थाने अवादेशः कार्कवाकव् कार्कवाकव सुप्रत्ययः अं पूर्वरूपं कार्कवाकवम् इति रूपं सिद्धं भवति। अथवा अन्ये ये त्रयः अर्थाः वर्तन्ते चातुरर्थिकाः, तेषु अर्थेषु अपि सङ्गतम् उदाहरणं चिन्तयितुं शक्यते। तदेव उक्तवान् ओर्गुणः आदिवृद्धौरपरत्वं, तत्सर्वम् अस्माभिः पठितम्। उदाहरणद्वयेपि वयं पश्यन्तः स्मः यत् ककारोपधः शब्दः वर्तते, करणच्छिद्रक इत्यत्र अपि उपधावर्णः ककारः वर्तते, कार्कवाक इत्यत्रापि उपधावर्णः ककारः एव वर्तते। ततः अन्यदुदाहरणमेकं दीयते, तत्र त्रैशङ्कवम् इति। तत्र त्रिशङ्कुना निवृत्तः कूपः एवं रीत्या विग्रहः क्रियते। मूलशब्दः तत्र भवति त्रिशङ्कु इत्यस्मात् तत्र प्रत्ययः विधीयते अण, आदिवृद्धिः त्रैशङ्कु गुणः त्रैशङ्को अवादेशः गुणः केन ओर्गुणः इत्यनेन त्रैशङ्कव, तदनन्तरं सुप्रत्ययः पूर्वरूपादिकं विधाय त्रैशङ्कवम् इति रूपं सिद्धं भवति इति। कोपधाच्च इत्यस्य क्रमशः त्रीणि उदाहरणानि अत्र प्रदत्तानि। तत्र वृत्तौ तु कर्णवेष्टकेन निर्वृत्तः कूपः कारणवेष्टकः कूपः इति एकम् उदाहरणम् अपि अन्यदपि दृश्यते। कार्कवाकवः इति तत्रापि वर्तते, त्रैशङ्कवः इत्यपि तत्र वर्तते। समीचीनम् इति तत्र एतावान् विशेषः कोपधाच्च इति सूत्रगतः भवति। इदानीं वयम् अग्रिमं सूत्रं पठामः। तत्र अग्रिमं सूत्रं भवति एवं, पठामि एकवारम्। क्षणकठजिलसेनिरढिञ्ञ फकफिङ्कट्कठकोरीहणकृशाश्वर्ष्य कुमुदकाशतृणप्रेक्षाश्मसखिसङ्काशवरपक्षकरणसुतङ्गमप्रगदिन्वराहकुमुदादिभ्यः। एकवारम् इतोपि पठामि। क्षणकठजिलसेनिरढिञ्ञ फक्फिङ्कट्कठकोरीहण कृशाश्वर्ष्य कुमुदकाशतृणप्रेक्षाश्मसखिसङ्काशबलपक्षकरणसुतङ्गमप्रगदिन्वराहकुमुदादिभ्यः इति। सूत्रे द्वे पदे स्तः। प्रथमं पदं किमिति चेत् क्षणकठजिलसेनिरढिञ्ञायाफकफिङ्कट्कः इति एकं पदं वर्तते। अत्र प्रथमा विभक्तिः वर्तते, बहुवचनं च वर्तते। सम्यक्। द्वितीयं पदं वर्तते अरीहणकृशाश्वर्ष्यकुमुदकाशतृणप्रेक्षाश्मसखिसङ्काशबलपक्षकर्णसुतङ्गमप्रगदिन्वराहकुमुदादिभ्यः इति। द्वितीयं पदं वर्तते। पञ्चमी विभक्तेः बहुवचनम् अत्र भवति। समीचीनम्। तत्र विग्रहः अधुना द्रष्टव्यः। प्रथमस्य पदस्य विग्रहं पश्यामः। प्रकृते उभयत्रापि इतरेतरयोगद्वन्द्वः वर्तते। सम्यक्।
तत्र विग्रहः एवं वञ्च प्रथमस्य पदस्य विग्रहं कथयन्नस्मि। वञ्च क्षण च का च ठक् ठच च अथवा इतः पूर्वं कश्च इति वक्तव्यं। वञ्च क्षण च कश्च ठच् च अथवा ठच् च इलश्च सश्च इनिश्च रश्च ढञ्च ण्यश्च यश्च फक् च फिङ् च इङ् च यश्च फक् च ठक् च उञ्छणकठ च इलस इनि रढिण्याय फकफिङ्ककठकः। एतेषां सप्तदशानां व्याख्यातारं पश्यन्तु। एतेषां सप्तदशानां द्वन्द्वात् प्रथमा बहुवचनं, नाम द्वन्द्वः अत्र वर्तते, तस्य बहुवचनम् अत्र वर्तते। द्वितीयस्य पदस्य विग्रहं दर्शयति। कथम्? अरीहण अरीहणश्च कृशाश्वश्च ऋष्यश्च। यद्यपि विग्रहः मया उच्यमानः वर्तते, व्याख्यात्रा तु मूलशब्दाः एव उक्ताः। अरीहणश्च कृशाश्वश्च ऋष्यश्च कुमुदश्च काशश्च तृणश्च अथवा तृणञ्च प्रेक्षञ्च अश्मा च सखिश्च अथवा सखा च। तद् उदाहरणे स्पष्टी भविष्यति, सखी वा सखा वा। यतः सखा इत्यत्रापि मूलशब्दः सखी इत्येव भवति खलु, अतः विग्रहे सखा इति एव वक्तव्यं स्यात्। अस्तु। सङ्काशश्च बलञ्च पक्षश्च कर्णञ्च सुतङ्गमश्च प्रगदिञ्च वराहश्च कुमुदश्च। अरीहणकृशाश्वर्षकुमुदकाश तृणप्रेक्षाश्म सखिसङ्काश बलपक्षकर्णसुतङ्गमप्रगदिनवराह कुमुदाः तेभ्यः। अरीहणकृशाश्वर्ष्य कुमुदकाश तृणप्रेक्षाश्म सखिसङ्काश बलपक्षकर्णसुतङ्गम प्रगदिन्वराह कुमुदादिभ्यः। नैव कुमुदाः इति खलु। इतोपि अत्र विग्रहः अस्ति। कथयति सप्तदशानां द्वन्द्वः। अस्तु, द्वन्द्वः कृतः। ततः कथयति एते आदयः येषां। के? एते ये सप्तदशशब्दाः परिगणिताः। एते आदयः येषां ते के? अरीहणकृशाश्वर्ष कुमुदकाश तृणप्रेक्षाश्म सखिसङ्काश बलपक्षकर्णसुतङ्गम प्रगदिन्वराह कुमुदादयः तेभ्यः। तेभ्यः केभ्यः? अरीहणकृशाश्वर्ष कुमुदकाश तृणप्रेक्षाश्म सखिसङ्काश बलपक्षकर्णसुतङ्गम प्रगदिन्वराह कुमुदादिभ्यः इति। एवं खलु। प्रकृते द्वन्द्वगर्भबहुव्रीहिः भवति इति अस्मिन् पदे इत्यर्थः। अतः पञ्चमी विभक्तेः एकवचनं बहुवचनम् इदं भवति। सम्यक्। अत्र पश्यन्तु, अत्र आहत्य सप्तदशगणाः वर्तन्ते। कति गणाः? सप्तदश। सम्यक्। तेषां गणानाम् अपि वयं पाठं करिष्यामः। तेषु गणेषु के शब्दाः पठिताः वर्तन्ते, तान् शब्दानपि वयं द्रक्ष्यामः। यथा यथा रूपसिद्धिं कुर्मः तथा तेषामपि अग्रे तत्तद्गणमपि वयं द्रक्ष्यामः। सम्यक्। अस्तु, तर्हि सूत्रार्थः कः? मूले कथयति। मूले तु कथयति, ततः पूर्वं किमपि कञ्चन विशेषं व्याख्याता कथयन्नस्ति। कथयति यथासङ्ख्यावगमाय कुमुदशब्दयोः एकशेषो न कृतः। नाम प्रकृते द्वितीयं पदमस्ति खलु, तत्र कुमुदशब्दः वारद्वयं पठितः। पश्यन्तु अवधानेन। कृशाश्वर्ष्य कुमुद इत्यत्र एकवारं पठितः। ततः प्रगदिन्वराह कुमुदादिभ्यः अन्ते अपि कुमुदशब्दः पठितः। नाम अस्मिन् सूत्रे प्रथमे पदे येषां प्रत्ययानां विधानं कर्तव्यं ते सप्तदशसङ्ख्याकाः वर्तन्ते, अर्थात् 17 वर्तन्ते।
येभ्यश्च एते सप्तदशप्रत्ययाः विधातव्याः ते अपि सप्तदश एव वर्तन्ते। ते के? ते गणाः वर्तन्ते। एवं खलु? नाम बहूनि सूत्राणि अकृत्वा एकेनैव सूत्रेण महान् विषयः सूत्रकारेण उच्यमानः वर्तते। सम्यक्। सप्तदश प्रत्ययाः अपि पठिताः, सप्तदश पृथक् पृथक् प्रत्ययाः अपि पठिताः, सप्तदश पृथक् पृथक् शब्दाः अपि पठिताः। अतः एतेभ्यः सप्तदशभ्यः शब्देभ्यः एते सप्तदशप्रत्ययाः भवन्ति। तत्र कुमुदशब्दः वारद्वयं पठितः। सरूपः सः शब्दः। तथापि सरूपस्यापि तस्य एकशेषः न कृतः। सरूपाणाम् एकशेष एकविभक्तौ। कुतः? यथासङ्ख्यनियमः विवक्षितः अस्ति अत्र। एकत्र कुमुदादिगणे केचन शब्दाः वर्तन्ते, अपरत्र कुमुदादिगणे भिन्नाः शब्दाः वर्तन्ते। अतः तेभ्यः तत्र भिन्नः भिन्नः प्रत्ययः अपि विहितः अस्ति। एवं खलु? पश्यन्तु तत्र अरीहण कृशाश्व ऋष्य कुमुद इति चतुर्थे स्थाने प्रथमः कुमुदशब्दः वर्तते। तस्मात् चतुर्थे स्थाने विद्यमानः प्रत्ययः अपेक्षितः। कः सः? ङिङ् छण क ठच् ठच् अपेक्षितः। अन्ते पठितः कुमुदादिगणः, तस्मिन् कुमुदशब्दः तु समानः स्यात्, परन्तु अन्ये शब्दाः भिद्यन्ते। भिद्येरन् तद् वयं गणपाठपठनसमये द्रक्ष्यामः। तस्मात् अन्तिमः प्रत्ययः भवति। कः सः? ठक्। एवं खलु? अतः यथासङ्ख्यनियमः यः वर्तते सः भग्नः न स्यात् इति एतदर्थं तत्र कुमुदशब्दः यः वर्तते सः वारद्वयं पठितः, गणद्वयं पृथक्तया कुमुदादिगणद्वयं निर्मितं, तस्माच्च पृथक् पृथक् प्रत्ययस्य विधानमपि कृतम् इति व्याख्याता तत्र कथयति। अग्रे प्रगतिन् शब्दे नकारलोपाभावस्तु इकारान्तत्वभ्रमनिरासाय इति। पश्यन्तु, प्रगतिन् शब्दः खलु पठितः। अन्तिमात् तृतीयः, अन्तिमः कः? कुमुदः। उपान्तिमः कः? वराहः। ततः पूर्वं प्रगतिन् इति। अतः तत्र समासे यदा नकारान्तस्य अस्य प्रयोगः अथवा पाठः सूत्रे क्रियमाणः वर्तते, तर्हि नकारस्य लोपेन किल भाव्यं? नकारः लुप्येत वा न वा? न लोपः प्रातिपदिकान्तस्य इति। तर्हि तथापि नकारः न लोपितः इति चेत् कदाचित् प्रगति इति इकारान्तः शब्दः पठितः वा इति एतादृशभ्रमस्य निवारणाय प्रगतिन् इत्यस्य नकारस्य अलोपः नाम लोपः न कृतः इति। इकारान्तत्वभ्रमनिरासाय तद् इति। समीचीनम्। अग्रे उच्यते द्वन्द्वान्ते श्रूयमाणस्य आदिशब्दस्य अहीरणादिषु प्रत्येकम् अन्वयः। एवं किल? एतं न्यायं वयं जानीमः। असकृत्श्रुतः वर्तते। कः? द्वन्द्वादौ द्वन्द्वमध्ये द्वन्द्वान्ते च श्रूयमाणं पदं प्रत्येकम् अभिसम्बध्यते इति। अतः द्वन्द्वान्ते यः आदिशब्दः अत्र श्रूयते तस्य प्रत्येकम् अहिरण इत्यादिभिः सप्तदशभिः तत्र गणैः सम्बन्धः भवति अथवा शब्दैः सम्बन्धः भवति। तथा च अग्रे कथयति अरीहणादिभ्यः वुञ् कृशाश्वादिभ्यः छण् इत्येवं सप्तदशवाक्यानि सम्पन्नानि। सप्तदशसूत्रार्थाः नाम एकस्य सूत्रस्य एव सप्तदशवाक्यानि सूत्रार्थत्वेन अत्र आयान्ति। अर्थात् अरीहण गणपतितेभ्यः शब्देभ्यः तत्र
वुञ् प्रत्ययः भवति इति एकं वाक्यं। समीचीनं। द्वितीयं कृशाश्वादिगणपठितेभ्यः शब्देभ्यः क्षणप्रत्ययः भवति इति द्वितीयं वाक्यं। ततः ऋष्यादिगणपठितेभ्यः शब्देभ्यः कप्रत्ययः भवति इति तृतीयं वाक्यं। ततः कुमुदादिगणे पठितेभ्यः शब्देभ्यः ठच् प्रत्ययः भवति। तदनन्तरं काशादिगणेभ्यः पठितेभ्यः शब्देभ्यः इल प्रत्ययः भवति। तदनन्तरं तृणादिगणेभ्यः पठितेभ्यः शब्देभ्यः स प्रत्ययः भवति। प्रेक्षादिगणेभ्यः पठितेभ्यः इनि इति प्रत्ययः भवति। अश्मादिगणे पठितेभ्यः शब्देभ्यः र इति प्रत्ययः भवति। सख्यादिगणे पठितेभ्यः शब्देभ्यः ढञ् इति प्रत्ययः भवति। सङ्काशादिगणे पठितेभ्यः शब्देभ्यः ण्यप् प्रत्ययः भवति। बलादिगणे पठितेभ्यः शब्देभ्यः य प्रत्ययः भवति। पक्षादिगणे पठितेभ्यः शब्देभ्यः फक् प्रत्ययः भवति। कर्णादिगणे पठितेभ्यः शब्देभ्यः फिञ् प्रत्ययः भवति। सुतङ्गमादिगणे पठितेभ्यः शब्देभ्यः इञ प्रत्ययः भवति। प्रगद्यादिगणे पठितेभ्यः शब्देभ्यः ञः प्रत्ययः भवति। वराहादिगणे पठितेभ्यः शब्देभ्यः फक् प्रत्ययः भवति। कुमुदादिगणे पठितेभ्यः शब्देभ्यः च ठक् प्रत्ययः भवति। एतादृशानि अत्र 17 वाक्यानि फलितानि भवन्ति। सम्यक्। एवं तर्हि प्रकृते एकम् एकं गणं स्वीकुर्मः, एकम् एकं प्रत्ययं स्वीकुर्मः, उदाहरणानि साधयामः। सर्वादौ प्रथमः गणः कः? तत्र व्याख्यात्रा किमुक्तं? तदाह किमाह 17 इति मूले उक्तं खलु, पश्यन्तु। 17 गणेभ्यः 17 क्रमात् स्युः इति कथयति व्याख्याता। अरीहणादि 17 गणेभ्यः उञादयः प्रत्ययाः क्रमात् स्युः इत्यर्थः। अपि च किमुक्तं मूले सूत्रार्थे? चतुरर्थ्याम् इति। अतः तत्र तदस्मिन् अस्ति इति देशे तन्नाम्नि तेन निवृत्तं तस्य निवासः अदूर्भवश्च इति चतुर्षु अर्थेषु प्रथमोच्चारितात् तत्तद्विभक्त्यन्तात् यथायोगं प्रत्ययाः इति फलितम् इति। तस्मिन् अर्थे अत्र प्रत्ययाः भवन्ति इति तत्र अर्थः लभ्यते। ते च 4 अर्थाः अस्माभिः पूर्वं पठिताः एव। अग्रे कथयति। एतेषु गणेषु चेतनवाचकाः अचेतनवाचकाश्च सन्ति। तत्र यथायोगं चतुर्थ्याः अन्वयः। नाम सर्वोऽपि शब्दः सदृशः नास्ति अत्र। कश्चन चेतनवाचकः वर्तते, कश्चन अचेतनवाचकः वर्तते, इत्येवं रीत्या शब्दाः प्रकृते वर्तन्ते। सम्यक्। अतः चतुरर्थ्यां ये 4 अर्थाः अस्माभिः पठिताः वर्तन्ते, तेषु 4 अपि अर्थेषु ते एव सङ्गताः अर्थाः अत्र प्रवर्तन्ते, येषां सन्दर्भानुरोधेन वा अथवा प्रकरणानुरोधेन काचित् सङ्गतिः तत्र भवति, अन्यथा न। एवं खलु। ततः इदानीं वयं सर्वादौ नाम गणशः गच्छामः। ग्रन्थकारः अपि गणशः तत्र उदाहरणानि प्रस्तौष्यति। अतः वयमपि तत्र गणशः उदाहरणसिद्धिं करिष्यामः। परन्तु तत्र सर्वादौ गणस्थान् शब्दान् अपि पठामः। सम्यक्। तत्र यद्यपि व्याख्यात्रा मध्ये सामान्यत्वात् बहूनां गणानां चर्चा न कृता, परन्तु वयं तु सर्वान् गणान् पठन्तः तेषां रूपाणां सिद्धिं कुर्वन्तः अग्रे गमिष्यामः। तर्हि सर्वादौ गणः भवति अरीहणादिगणः। तर्हि सर्वादौ अरीहणादिगणे के शब्दाः भवन्ति, तेषां शब्दानां पाठम् एकवारं कुर्मः। अरीहणादिगणः इत्थं भवति, भवन्तः शृण्वन्तु अथवा पुस्तके गणपाठपुस्तके गणपाठमपि पश्यन्तु।
अरीहण अहीरण उभयथा अपि शब्दः श्रूयते। द्रुघण द्रुहण भलग भगल उलन्द किरण साम्परायण क्रौष्ट्रायण औष्ट्रायण त्रैगर्तायन मैत्रायण भास्त्रायण वैमतायण वैमतायन गौमतायन सोमतायन सौसायन धौमतायन सौमासन ऐन्द्रायण कौन्द्रायण कौद्रायण खाडायन शाण्डिल्यायन रायस्पोष विपथ विपाश उद्दण्ड उदञ्चन खाण्डवीरण वीरण काशकृत्स्न जाम्बवत शिंशप रैवत रेवत बिल्व सुयज्ञ शिरीष बधिर जम्बु खदिर सुशर्मन् सशर्मन् भलतृ भलन्दन खण्डु कलन यज्ञदत्त इति एते शब्दाः अस्मिन् गणे पठिताः वर्तन्ते। सम्यक्। एतावन्ति सर्वाणि उदाहरणानि तु अत्र ग्रन्थकारेण न प्रदत्तानि वर्तन्ते, परन्तु एकमेकम् उदाहरणं दत्त्वा सः अग्रे गच्छन्नस्ति। पश्यन्तु, मूले पश्यन्तु किम् उक्तवान्। अरीहणादिभ्यः वुञ् नाम प्रथमं तं गणं तत्तत्सङ्ख्याकं गणं गृहीत्वा तत्तत्सङ्ख्याकं प्रत्ययं तेन सह योजयित्वा एकम् एकम् उदाहरणं यच्छन्नस्ति। कथयति अरीहणेन निवृत्तम् आरीहणकम् इति। कश्चन वर्तते अरीहणः, तस्य नाम व्यक्तिविशेषः, तस्य नाम। तेन निर्वृत्तं यत्किमपि नगरं वा अथवा यत्किमपि तद् आरीहणकं भवति। तर्हि अरीहणशब्दात् वुञ् प्रत्ययः, वुञः वु अवशिष्यते। अरीहणवु ञत्वात् आदिवृद्धिः, आरीहणवु वुस्थाने अकादेशः, आरीहण अक। आरीहण इत्यत्र णकारोत्तरवर्ती यः अकारः तस्य लुक् आरीहण इति रूपं सिद्धं भवति। नैव आरीहण अक आरीहणक सुप्रत्ययः सु अं पूर्वरूपादिकं विधाय आरीहणकम् इति रूपं सिद्धं भवति। समीचीनम्। इति प्रथमस्य गणस्य एकं शब्दं निर्मितवान् अथवा साधितवान्, रूपसिद्धिं कृतवान्। ततः अन्येपि ये शब्दाः सन्ति रिक्ते काले भवन्तः तेभ्यः अपि वुञ इति प्रत्ययं कृत्वा तत्र रूपं निर्मातुं शक्नुवन्ति। यथा एकं प्रसिद्धं शब्दं पश्यन्नस्मि अहम्। अरीहणगणे यज्ञदत्त इति शब्दः वर्तते। तर्हि यज्ञदत्तेन निर्वृत्तम् अथवा या कापि तत्र चतुरर्थी भवितुम् अर्हति, नाम चातुरर्थिकः कोऽपि अर्थः भवितुम् अर्हति। तर्हि यज्ञदत्तेन निर्वृत्तं याज्ञदत्तकम् एवं रीत्या साधयितुं शक्यते। खदिरेण निर्वृत्तं खादिरकम् तादृशाः शब्दाः तत्र वर्तन्ते। अस्तु, इदानीं गणान्तरं पश्यामः। अग्रिमः गणः वर्तते कृशाश्वादिगणः, एवं खलु। तस्मिन् गणे के शब्दाः पठिताः तान् एकवारं पठामः। कृशाश्व, अरिष्ट, अरिष्म, वेश्मन्, विशाल, लोमश, रोमश, रोमक, लोमक, शबल, कूटवर्चल, सुवर्चल, सुकर, सूकर, प्रातर्, प्रतर, सदृश, पुरग, पुराग, मुख, धूम, अजिन, विनत, अवनत, कुविद्यास, कुविट्ट,
इत्यास पराशर अरुसु अयस् मौदद्गत्याकर एषः विशिष्टः कश्चन शब्दः अस्ति मौदद्गत्याकर अपि च मौद्रल्य युकर एते शब्दाः कृशाश्वादिगणे दृश्यन्ते सम्यक् तत्र एकम् उदाहरति किं वदति तत्र मूले कृशाश्वादिभ्यश्चण् किम् उदाहरति कार्षाश्वीयं तर्हि कथं तत्र विग्रहः कृशाश्वेन निर्वृत्तम् इति विग्रहः तर्हि तत्र कृशाश्व इति यः शब्दः तस्मात् शब्दात् नाम तदेव सुबन्तात् टा इति प्रत्ययः खलु कृशाश्वेन इति विग्रहः क्रियते अतः सुबन्तात् मुञ्छण् कटशीलसेन इत्यनेन सूत्रेण छण् इति प्रत्ययः छणणित् अतः आदिवृद्धिः भवति शब्दः कः कृशाश्व तत्र आदिः अच् कः ऋ तस्य स्थाने आर् इति वृद्धिः भवति सम्यक् तत्र कार्षाश्व छ स्थाने इ आदेशः कार्षाश्व इय पुनः कार्षाश्व इत्यत्र वकारात् परतः यः अकारः तस्य लुक् भवति कार्षाश्व इय कार्षाश्वीय इति रूपं सिद्धं भवति सम्यक् सु अं पूर्वरूपं कार्षाश्वीयम् इति रूपं सिद्धं भवति तर्हि कृशाश्वेन निर्वृत्तं किं भवति कार्षाश्वीयम् इति भवति एवमेव अस्मिन् गणे अन्ये ये शब्दाः पठिताः सन्ति तेभ्यः अपि छण् प्रत्ययविधानद्वारा चतुर्थ्यां विवक्षितायां तानि रूपाणि साधयितुं शक्यन्ते समीचीनम् अग्रिमः गणः वर्तते ऋष्यादिगणः ऋष्यादिगणे के शब्दाः पठिताः तान् आदौ पश्यामः आम् एतत्तु भवन्तः जानन्ति एव यत् अत्र मूले ते शब्दाः न सन्ति न सञ्चेदपि तत्र एते शब्दाः अस्माभिः गणपाठात् भवन्ति द्रष्टव्याः समीचीनम् सम्यक् अस्तु भवतु आम् तर्हि ऋष्यादिगणे पठितान् शब्दान् पश्यामः के शब्दाः सन्ति इति चेत् ऋष्य हृष्य ततः परं न्यग्रोध शर निलीन निवास निवात निधान निबन्धन निबन्ध विबद्ध परिगूढ उपगूढ असनि सित मत वेश्मन् उत्तराश्मन् अश्मन् स्थूलबाहु खदिर शर्करा अनडुः अनडुः अरडु परिवंश वेणु वीरण खण्ड दण्ड परिवृत्त कर्दम अंशु ये ते शब्दाः ऋष्यादिगणे पठिताः वर्तन्ते सम्यक् तत्र कथयति मूलकारः ऋष्यादिभ्यः कः ऋष्यकम् इति नाम ऋष्यादिगणे पठितेभ्यः शब्देभ्यः कप् प्रत्ययः भवति तर्हि ऋष्य इत्यस्मात् शब्दात् कस्मिन् अर्थे तदेव चातुरर्थिके गम्यमाने अथवा चतुर्थ्यां विवक्षिते तर्हि तत्र ऋष्याः सन्ति अस्मिन् देशे इति विग्रहः कर्तव्यः खलु सः देशः तद्देशः ऋष्यकम् इति नाम नपुंसकत्वं लोकात् तत्र द्रष्टव्यं सम्यक् ऋष्यः मृगविशेषः भवति यस्य 12 शृङ्गाणि भवन्ति नाम 12 संख्याकानि शृङ्गाणि इव दृश्यन्ते यद्यपि शृङ्गद्वयमेव भवति परन्तु तस्य 12 स्थानेषु तत्र ऊर्ध्वभागः दृश्यते द्वयोः शृङ्गयोः अतः तादृशः मृगविशेषः अस्तु
इदानीम् अग्रिमः गणः वर्तते कुमुदादिगणः। तस्मिन् गणे के के शब्दाः पठिताः तद् अधुना वयं द्रक्ष्यामः। सम्यक्। तत्र वारद्वयं कुमुदादिगणः अस्ति। एषः एकः, अन्ते च अपरः आगमिष्यति। अतः अस्य शब्दान् अवधानेन शृण्वन्तु। अन्ते पठित्वा इदञ्च जानन्तु, किं द्वयोः शब्दाः समानाः वा पृथक् पृथक् वा। पृथक् पृथक् एव सन्ति इति मया उच्यते, तथापि भवन्तः तत्र अवधानं कुर्वन्तु। भवतु। तर्हि कुमुदादिगणे के के शब्दाः सन्ति इति चेत् कुमुद, शर्करा, न्यग्रोध। गतगणे अपि न्यग्रोधशब्दः आसीत्। इक्कट, सङ्कट, कङ्कट, गर्त, बीज, परिवाप, निर्यास, शकट, कच, मधु, शिरीष, अश्व, अश्वत्थ, बल्वज, यवास, कूप, विकङ्कट, दशग्राम इति तत्र एते शब्दाः अस्मिन् गणे पठिताः। तत्र एकम् उदाहरति। मूलकारः, ग्रन्थकारः कथयति, कुमुदादिभ्यष्ठच् कुमुदिकं। कुमुदादिगणपठितेभ्यः शब्देभ्यः ठच् प्रत्ययो भवति इति। कः अर्थः? कुमुदेन निर्वृत्तम् इति अर्थः। अतः तत्र कुमुदशब्दात् ठच् प्रत्ययः। आदिवृद्धिप्रसङ्गः नास्ति। ठकारस्य ठस्य एकः इत्यनेन इकादेशः। कुमुद इक। तत्र दकारोत्तरवर्तीयः अकारः, तस्य लोपः। कुमुद् इक मेलनेन कुमुदिक, सु अं कुमुदिकम् इति रूपं सिद्ध्यति। समीचीनम्। ततः तत्र अग्रे पठ्यते। नाम अग्रिमः गणः भवति काशादिगणः। काशादिगणे एते शब्दाः भवन्ति। के? काश, पाश, अश्वत्थ, पलाश, पीयूष, चरण, वास, नड, वन, कर्दम, कच्छूल, कङ्कट, गुह, बिस, तृण, कर्पूर, बर्बर, मधुर, ग्रह, कपित्थ, जतु, सीपाल। एते शब्दाः भवन्ति। समीचीनम्। तर्हि प्रकृते कथयति मूले काशादिभ्य इलः। काशादिगणे पठितेभ्यः शब्देभ्यः इलः प्रत्ययः, इलः इति प्रत्ययः भवति। चातुरार्थिके अर्थे गम्यमाने। किं तत्र उदाहरणं साधनीयम् अस्माभिः? काशिलः इति। काशेन निर्वृत्तः, काशः कश्चन व्यक्तिविशेषः, जनविशेषो वा, तेन निर्वृत्तः काशिलः इति। तर्हि काशशब्दात् इलप्रत्ययः। भत्वात् शकारोत्तरवर्ती यः अकारः तस्य लोपः भवति यस्येति चैत्यनेन, अतः काशिलः इति सिद्ध्यति। सम्यक्। एवमेव अन्येपि शब्दाः वर्तन्ते। शर्करा इत्यस्मात् शार्करिलः, न्यग्रोधिलः, इक्कटिलः, सङ्कटिलः, कङ्कटिलः, गर्तिलः, बीजिलः, परिवापिलः, निर्यासिलः। एवं रीत्या मधुशब्दोऽपि अस्ति। मधविलः एवं रूपं निर्मातव्यं। ततः यवासिलः, कूपशब्दोऽपि अस्ति। कूपाः सन्ति अस्मिन् देशे इति देशः कूपिलः देशः इत्यपि वक्तुं शक्नुमः। अतः तेषु विशिष्टेषु शब्देषु अपि दृष्टिः कर्तव्या। यद्यपि सर्वत्रैव दृष्टिं कुर्वन्तः स्मः वयं, गणपाठपठनस्य प्रयोजनं किं? तस्मिन् समये एव सः प्रत्ययः, गणपाठस्थशब्दपठनसमये एव सः प्रत्ययः तेन शब्देन सह युक्तः भवतु। व्यवहारे, अपेक्षिते काले, व्यवहारकाले च तस्य
प्रयोगः भवतु तावदेव। अपि च ऋषिग्रन्थः एषः गणपाठः अपि। अतः ऋषिवचनम् अस्माभिः जीवने सकृद्वा एकवारं पठनीयम् इति कृत्वापि गणपाठाः अवश्यं पठनीयाः। अतः एतत् सर्वं व्यर्थम् इति तु न चिन्तनीयं, श्रद्धया पठनीयम्। अग्रिमः गणः तृणादिगणः। तस्मिन् गणे एते शब्दाः भवन्ति के? तृण, नड, मूल, वन, पर्ण, वर्ण, वराण, बिल, पुल, फल, अर्जुन, अर्ण, युवर्ण, बल, चरण, बुस एते शब्दाः वर्तन्ते। तर्हि मूले कथयति तृणादिभ्यः सः, नाम तृणादिगणे पठितेभ्यः शब्देभ्यः स इति प्रत्ययः भवति, अकारान्तः स इति प्रत्ययः। सम्यक्। तर्हि कथमत्र उदाहरणं, किम् उदाहरणं दत्तं? तृणसं। तृणैः निर्वृत्तं तृणसं, मूलेन निर्वृत्तं मूलसं। वनानि सन्ति अस्मिन् देशे इति वनसः, पर्णसः, वर्णसः, वराणसः, बिलसः, पुलसः, फलसः, अर्जुनसः, अरणसः, युवर्णसः, बलसः, चरणसः, बुससः एतादृशाः विशिष्टाः प्रयोगाः अत्र सिद्ध्यन्ति। सम्यक्। अग्रिमः गणः प्रेक्षादिगणः। सम्यक्। प्रेक्षादिगणे के शब्दाः सन्ति तत्र दृष्टिं कुर्मः। आम्, प्रेक्षा, ततः परं फलका, हलका हलका इति शब्दः हिन्दी उर्दू भाषायामपि अस्ति, अत्रापि दृश्यते, नाम अयमपि पाठः दृश्यते, हलका। तदनन्तरं परन्तु अत्र अर्थभेदः, अत्र भिन्नः अर्थः, हिन्द्याम् उर्दू इत्यादिषु तु भिन्नः अर्थः भवतु। बन्धुका, ध्रुवका, क्षिपका, न्यग्रोध, इक्कट, कङ्कट, सङ्कट, कट, कूप, बुक, पुक, पुट, मह, परिवाप, यवाश, धुवक, गर्त, कूपक, हिरण्य इति। ये ते शब्दाः प्रेक्षादिगणे पठिताः। मूले किं कथयति? प्रेक्षादिभ्य इनिः, नाम प्रेक्षादिगणे पठितेभ्यः शब्देभ्यः इनि इति प्रत्ययो भवति। तत्र व्याख्याता किं कथयति पश्यन्तु। एतावता किमपि नोक्तवान्, अत्र किमपि कथयति, तर्हि विशेषः कश्चन स्यात् वा? पश्यामः। कथयति प्रेक्षते इति प्रेक्षः तेन निर्वृत्तम् इत्यर्थः। प्रेक्षया निर्वृत्तं वा, निर्वृत्तम् इति वा इति। एषः प्रेक्षशब्दमपि स्वीकुर्वन् अस्ति, प्रेक्षा इति आकारान्तमपि स्वीकुर्वन् अस्मि। गणपाठे तु अस्माभिः प्रेक्षा इति दृष्टम्। अतः एतेन शब्दद्वयमपि स्वीक्रियमाणं वर्तते। अतः प्रेक्षया निर्वृत्तं किं भवति? निर्वृत्तः कः भवति? प्रेक्षी इति भवति। मूले पुल्लिङ्गस्थम् उदाहरणं दत्तं वर्तते। अतः प्रेक्षया निर्वृत्तम् इति कथमुच्यते? प्रेक्षया निर्वृत्तः इति अर्थः। वक्तुं शक्यते, अर्थनिर्देशे क्लेशो नास्ति। अतः मूलसूत्रे तेन निर्वृत्तम् इत्येव उक्तम्। अतः अस्तु, क्लेशो नास्ति, समीचीनं। तर्हि प्रेक्षा इनि, इनि इत्यस्य इन् अवशिष्यते। भत्वात् आलोपः, प्रेक्ष इन्, प्रेक्षिन् सुप्रत्ययः स्वादिकार्ये सति नाम शौच इत्यनेन इकारस्य दीर्घः भवति। प्रेक्षीन् सु, सोर्लोपः हल्ङ्यादिना। ईकार तत्र नकारस्य च नलोपः प्रातिपदिकान्तस्य इत्यनेन लोपः भवति। प्रेक्षी इति रूपं च तत्र सिद्धं भवति। सम्यक्। इति एषः एकः गणः। अपरः अग्रिमः गणः भवति अश्मादिगणः। सम्यक्। अश्मादिगणे के के शब्दाः पठिताः वर्तन्ते तत् पश्यामः। आम्, अश्मन्, यूथ, ऊष, मीन, नद, दर्भ,
वृन्द गुद खण्ड नग शिख कीट पाम कंद कांद पुल गौह गुड कुण्डल पीन गुह एते शब्दाः वर्तन्ते। तत्र कथयति व्याख्याता अस्मादिभ्यो रः इति। अस्मादिगणप्रत्ययेभ्यः शब्देभ्यः रप्रत्ययः भवति। तर्हि कथम् उदाह्रियते, किम् उदाह्रियते? अश्मरः। कथं तत्र विग्रह नाम उदाहरणं स्वीकर्तव्यम्? अश्मानः सन्ति अस्मिन् देशे। अश्मा नाम पाषाणः। सः देशः अश्मरो देशः, अश्मरः इति। तर्हि अश्मन् इति शब्दात् रप्रत्ययः। न लोपः प्रातिपदिकान्तस्य इत्यनेन नकारस्य लोपः भवति। अश्मर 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 सुप्रत्ययः सस्य ऋत्वविसर्गे सति अश्मरः इति रूपं सिद्धं भवति। सम्यक्। अवशिष्टान् गणान् अग्रिमे पाठे वयं द्रक्ष्यामः। सद्यः तावत् अत्रैव तत्र अद्यतनपाठस्य उपसंहरणं कुर्मः। मङ्गलं मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च तद्धितप्रकरणस्यास्य तद्धितप्रकरणे तद्धितेषु चातुरर्थिकप्रकरणस्यास्य तृतीयः पाठः सम्पन्नताम् अगात्।